इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः चतुर्दशोऽध्यायः। श्रीशुक उवाच निशम्य कौशारविनोपवर्णिताम् हरेः कथां कारणसूकरात्मनः पुनः स पप्रच्छ तं बुध्यथाञ्जलिः न चाति तृप्तो विदुरो धृतौ रतः। विदुर उवाच तेनैव तु मुनिश्रेष्ठ हरिणा यज्ञमूर्तिना आदिदैत्यो हिरण्याक्षो हतयज्ञानुशुश्रुम तस्य चोद्धरतः क्षोणिम् स्वदंष्ट्राघ्रेण लीलया दैत्यराजस्य च ब्रह्मन् तस्माद्धेतोरभून्मृधः। मैत्रेय उवाच साधु वीर त्वया पृष्टम् अवतार कथां हरेः यत्त्वं पृच्छसि मर्त्यानां मृत्युपाशविशातनीम् ययोत्तानपदः पुत्रो मुनिना गीतयार्भकः मृत्योर्कृत्वैव मूर्ध्न्यङ्घ्रिम् आरुरोह हरेः पदम् अत्रापीतिहासोऽयं श्रुतो मे वर्णितः पुरा ब्रह्मणा देवदेवेन देवेनामनुपृच्छताम् दितेर्दाक्षायणेक्षत्थः मारीचं कश्यपं पतिम् अपत्यकामाचकमे सन्ध्यायां हृच्छयार्पिता इष्ट्वाग्निजिह्वं पयसा पुरुषं यजुषां पतिं निम्लोचत्यर्क आसीनम् अग्न्यघारे समाहितं। दितिरुवाच येष मां त्वत्कृते विद्वन् कामातशरासनः धुनोति दीनां विक्रम्य रम्भाम् इव मतङ्गजः तद्भवान् दह्यमानायां सपत्नीनां समृद्धिभिः प्रजावतीनां भद्रं ते मय्यायुङ्क्तामनुग्रहम् भर्तर्याप्तोर्मानानां लोकान्नाविशते यशः पतिर्भवद्विदो यासां प्रजया ननुजायते पुरा पिता नो भगवान् दक्षो दुहितृवत्सलः तं वृणीत वरं वत्सा इत्यपृच्छत नः पृथक् स विदिध्वात्मजानाम्नो भावं सन्तानभावनः त्रयोदशादधातासां यास्ते शीलमनुव्रताः अथ मे कुरु कल्याण कामं कञ्जविलोचन आर्तोपसर्पणं भूमन् अमोघं हि महीयसि इति तां वीरमारीचः कृपणां बहुभाषिणीं प्रत्याहानुनयन् वाचा प्रवृद्धानङ्गकश्मलां येष तेऽहं विदास्यामि प्रियं भीरुयधिच्छसि तस्याः कामं न कः कुर्यात् सिद्धिस्त्रैवर्गिकी यतः सर्वाश्रमानुपादाय स्वाश्रमेण कलत्रवान् व्यसनार्णवमत्येति जलयानैर्यथार्णवम् यामावुरात्मनो ह्यर्धं श्रेयस्कामस्य मानिनी यस्यां स्वधुरं मध्यस्य पुमांश्चरति विज्वरः यामाश्रित्येन्द्रियारातीन् दुर्जयान् इतराश्रमैः वयं जयेमे हेलाभिः दस्यून् दुर्गपतिर्यता न वयं प्रभवस्तां त्वाम् अनुकर्तुं गृहेश्वरी अप्यायुषा वाक्कार्त्स्येन ये चान्ये गुणगृध्नवः
अतापि कामं एतं ते प्रजात्यै करवाण्यलं यथा मां नातिवोचन्ति मुहूर्तं प्रतिपालय एषा घोरतमा वेला घोराणां घोरदर्शना चरन्ति यस्यां भूतानि भूतेशानुचरानिह एतस्यां साध्विसन्ध्यायां भगवान् भूतभावनः परीतो भूतपर्षद्भिः वृष्णीनाटति भूतराट् श्मशानचक्रानिलधूलिधूम्रविकीर्णविद्योत जटाकलापः भस्मावकुण्डामलरुक्मदेहो देवस्त्रिभिः पश्यति देवरस्ते न यस्य लोके स्वजनः परो वा नात्याधृतो नोत कश्चिद्विगर्ह्यः वयं व्रतैर्यच्चरणापविद्धाम् आशास्महे जाम्भत बुद्धभोगाम् यस्यानवध्याचरितं मनीषिणो गृह्णन्त्यविद्यापटलं बिभित्सवः निरस्तसाम्यातिशयोऽपि यत्स्वयं पिशाचचर्यामचरद्गतिसतां हसन्ति यस्याचरितं हि दुर्भगाः स्वात्मन्रतस्या विदुषः समीहितं यैर्वस्त्रमाल्याभरणानुलेपनैः स्वभोजनं स्वात्मतयोपलालितम् ब्रह्माधयो यत्कृतसेतुपाला यत्कारणं विश्वम् इदं च माया आज्ञाकरी तस्य पिशाचचर्या अहो विभुं नश्चरितं विडम्बनं मैत्रेय उवाच सैवं संविदिते भर्त्रा मन्मतोन्मतितेन्द्रिया जग्राहवासो ब्रह्मर्षेः वृषलीव गतत्रपा स विदित्वात भार्यायाः तं निर्बन्धं विकर्मणि नत्वादिष्टाय रहसि तया तोपविवेशः अतोपस्पृश्य सलिलं प्राणानायं यवाग्यतः ध्यायन् जजापविरजं ब्रह्मज्योतिस्सनातनं दितिस्तु व्रीडिता तेन कर्मावध्येन भारत उपसंगम्य विप्रर्षिम् अधोमुख्याभ्यभाषत दितिरुवाच मामे गर्भम् इमं ब्रह्मन् भूतानां वृषभोऽवतीत् रुद्रः पतिर्हि भूतानां ईस्याकरवमंहसं नमो रुद्राय महते देवायोग्राय मीडुषे शिवाय न्यस्तदण्डाय धृतदण्डाय मन्यवे स नः प्रसीदतां भामो भगवान् उर्वानुग्रहः व्यादश्याप्यनुकम्प्यानां स्त्रीणां देवः सतीपतिः मैत्रेय उवाच स्वसर्गस्याशिषं लोक्याम् आशासानां प्रवेपतीं निवृत्तसन्ध्यानियमो भार्यामाह प्रजापतिः कश्यप उवाच अप्रायत्न्याधात्मनस्ते दोषान् मुहूर्तिकाधुथ मन्निदेशातिचारेण देवानां चातिहेलनात् भविष्यतस्तवा भद्रौ अभद्रे जाटराधमौ लोकान् सपालान् त्रिंश्चण्डी मुहुराग्रन्दयिष्यतः प्राणिनां यनमानानां दीनानाम् अकृतागसां स्त्रीणां निगृह्यमानानां कोपितेषु महात्मसु
तथा विश्वेश्वरः क्रुद्धो भगवान् लोकभावनः हनिष्यध्यावतीर्यासौ यथाध्रीन् शतपर्वदृक्। दितिरुवाच वदं भगवता साक्षात् सुनापोधारबाहुना आशासे पुत्रयोर्मह्यं मा क्रुद्धाद् ब्राह्मणाद् विभो न ब्रह्मदण्डदग्धस्य न भूतभयदस्य च नारकाश्चानुगृह्णन्ति यां यां योनिमासो गतः। कश्यपोवाच कृतशोकानुतापेन सद्यः प्रत्यवमर्शनात् भगवद्युर्माना च भवेमय्यपि चादरात् पुत्रस्यैव तु पुत्राणां भवितैकः सतां मतः गास्यन्ति यद्यशः शुद्धं भगवद्यशसा समम् योगैर्हेमेव दुर्वर्णं भावयिष्यन्ति साधवः निर्वैरादिभिरात्मानं यच्चीलम् अनुवर्तितुम् यत्प्रसादाधिदं विश्वं प्रसीदति यथात्मकं तस्वधृग्भगवान् यस्य तोष्यते अनन्ययादृशा स वै महाभागवतो महात्मा महानुभावो महतां महिष्टः प्रवृद्धभक्त्या ह्यनुभाविताश्रये निवेश्य वैकुण्ठम् इमं विहास्यति अलम्पटशीलधरो गुणाकरो हृष्टः परर्ध्या व्यतितो दुःखितेषु अभूतशत्रुर्जहतः शोकहर्ता नैदागिकं तापं विभोढुराजः अन्तर्बहिष्ठामलब्धनेत्रं स्वपूरुषेच्छानुग्रहीतरूपं पौत्रस्तव श्रीललनाललामं दृष्टा स्फुरत्कुण्डलमण्डिताननं। मैत्रेय उवाच श्रुत्वा भागवतं पौत्रम् अमोधत दितिर्भृशं पुत्रयोश्च वदं कृष्णाद् विदित्वासीन्महामनाः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दितिकश्यपसंवादे चतुर्दशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।